नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकि रामायणम् आरण्यकाण्डं द्विसप्ततितमः सर्गः। सीताधिगमोपायः। एवमुक्तौ तु तौ वीरौ कबन्तेन नरेश्वरौ गिरिप्रतरमासाद्य पावकं विससर्जतुः। लक्ष्मणस्तु महोल्काभिः ज्वलिताभिसमन्ततः चितामादीपयामास सा प्रज्ज्वाल सर्वतः। तच्छरीरं कबन्धस्य घृतपिण्डोपमं महत् मेधसा पच्यमानस्य मन्दं दहति पावकः। सविदूय चितामाशु विधूमोऽग्निरिवोत्थितः। अरजे वाससी बिभ्रद् मालां दिव्या महाबलः। ततश्चिताया वेगेन भास्वरो विमलाम्बरः उत्पपादाशु संहृष्टः सर्वप्रत्यङ्गभूषणः। विमाने भास्वरे तिष्ठन् हंसयुक्ते यशस्करे प्रभया च महातेजाः दिशो दश विराजयन्। सौन्दरीक्षगतो रामं कबन्तो वाक्यमब्रवीत् शृणु राघव तत्त्वेन यथा सीतामवाप्स्यसि। रामषड्युक्तयो लोके याभिः सर्वं विमृश्यते परिमृष्टो दशान्तेन दशाभागेन सेव्यते। दशाभागगतो हीनः त्वं हि रामः स लक्ष्मणः यत्कृते व्यसनं प्राप्तं त्वया दारप्रदर्शनं तदवश्यं त्वया कार्यः। ससुहृत् सुहृदां वर अकृत्वा हिनते सिद्धिम् अहं पश्यामि चिन्तयन्। श्रूयतां राम वक्ष्यामि सुग्रीवो नाम वानरः भ्रात्रा निरस्तक्रुद्धेन वालिना शक्रसूनुना। ऋष्यमूके गिरिवरे पम्पापर्यन्तशोभिते निवसत्यात्मवान् वीरः चतुर्भिः सह वानरैः। वानरेन्द्रो महावीर्यः तेजोवानमितप्रभः सत्यसन्धो विनीतश्च धृतिमान् मतिमान् महान्। दक्षप्रगल्पो द्युतिमान् महाबलपराक्रमः भ्रात्रा विवासितो राम राज्यहेतोर्महाबलः। सते सखायो मित्रं च सीताया परिमार्गणे भविष्यति हे राम मा च शोके मनः कृताः। भवितव्यं हि यच्चापि न तच्छक्यं निहान्यता कर्तुम् इक्ष्वाकुशार्दूल कालो हि दुरतिक्रमः। गच्छ शीघ्रमितो राम सुग्रीवं तं महाबलं वयस्यं तं कुरु क्षिप्रम् इतो गद्वाद्य राघव। अद्रोहाय समागम्य दीप्यमाने विभावसौ स च ते नावमन्तव्यः सुग्रीवो वानराधिपः। कृतज्ञः कामरूपी च सहायार्थी च वीर्यवान् शक्तौ ह्यद्य युवां कर्तुं कार्यं तस्य चिकीर्षितं। कृतार्थो वा कृत्यं तव करिष्यति स रुक्षरजसः पुत्रः पम्पामटति शङ्कितः। भास्करस्यौरसः पुत्रः बालिना कृतकिल्बिषः सन्निधायायुधं क्षिप्रं ऋष्यमूकालयं कविं। कुरु राघव सत्येन वयस्यं वनचारिणं सहि स्थानानि सर्वाणि कास्न्येन कपिकुञ्जरः। नरमांसाशिनां लोके नैपुण्यादधिगच्छति न तस्या विदितं लोके किञ्चिदस्ति हि राघव। यावत् सूर्यप्रतपति सहस्रांशुररिन्दम सनदीर्विपुलान् शैलान् गिरिदुर्गानि कन्दरान्। अन्वेक्ष्य वानरैः सार्धं पत्नीं ते दिगमिष्यति वानरां च महाकायान् प्रेषयिष्यति राघव। दिशो विचेतुं तां सीतां त्वद्वियोगेन शोचति स ज्ञास्यति वरारोहां निर्मलां रावणालये।
समेरुशृङ्गाग्रगदामनिन्दितां प्रविश्य पातालतलेऽपि वाश्रितां प्लवङ्गमानां प्रवरस्तव प्रियां निगत्य रक्षांसि पुनः प्रदास्यति। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे सीताधिगमोपायो नाम द्विसप्ततितमः सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो रामः प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।